श्रीविलासप्रभारामचिदानन्दविलासिनी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। स्वर्गलोकवसद्देवराजपूजितरूपिणी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। मर्त्यलोकप्राणिकोटिकृतपूजाविमोदिनी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। पाताळलोकसंवासि दैत्यसंस्तवनन्दिनी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। समस्तगणसाम्राज्यपालनानन्दमूर्तये लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। वेदोक्तधर्मसञ्चालि जनतानन्ददायिनी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। धार्मिकाञ्चितसर्वार्थसम्पादकहितैषिणी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। औचित्यकामनापूर्णसमाराधकरक्षिणी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। मोक्षसाधनमार्गस्थजनताफलदायिनी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। कर्ममार्गसुकर्माढ्यसुजनोत्सवकारिणी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। उपासनोद्यमासक्तभक्तमानसहंसिनी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। ज्ञानमार्गप्रभाराशिसन्धातृशुभकारिणी लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। सत्यनारायणानन्दसन्धानकरुणात्मनि लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। सत्यनारायणानन्दसन्धानकरुणात्मनि लक्ष्मी मरकतोल्लासि गणनाथाय मङ्गलम्। सत्यनारायणानन्दसन्धानकरुणात्मनि